ऋणमोचनमङ्गलस्तोत्रं मङ्गलभूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च समगानां कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन अङ्गारको यमश्चैव सर्वरोगापहारक वृष्टेकरतापहर्ता च सर्वकामफलप्रद। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणनु न जायते तस्य धननु शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदारुभे न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुरारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतम् महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। इति श्रीस्कन्दपुराणे भार्गवप्रोक्तम् ऋणमोचनमङ्गलस्तोत्रं सम्पूर्णम्।